बृहस्पति के प्रभाव को कम करने के लिए गुरुवार के दिन सुबह सबसे पहले उठकर नहाएं, पीले कपड़े पहनें। बृहस्पति देव की फोटो या केले के पेड़ के पास बैठें, धूप बत्ती और दीपक जलाएं, चने की दाल और गुड़ का भोग बनाएं। इसके बाद हल्दी या रुद्राक्ष की माला से बृहस्पति देव के इन मंत्रों का जाप आप कर सकते हैं। गुरु बृहस्पति सभी देवताओं के गुरु हैं और उन्हें ब्रह्मांड का सारा ज्ञान है, इसलिए इस मंत्र के साथ कोई भी नया काम शुरू करने से सौभाग्य की प्राप्ति होती है। बृहस्पति मंत्र का जाप करने से भगवान बृहस्पति का आशीर्वाद प्राप्त होता है और सभी काम बनने लगते हैं। प्यारे भक्तों, चुने हुए बृहस्पति मंत्र का जाप करने से सभी प्रकार की देरी टल जाती है और लोगों को स्वाभाविक रूप से सफलता मिलती है। इस मंत्र के जाप से कुंडली में बृहस्पति की स्थिति के शुभ प्रभाव बढ़ जाते हैं और अशुभ गुरु के नकारात्मक प्रभाव कम हो जाते हैं और सभी काम बनने लगते हैं। आपकी रुकी हुई इच्छा में पूर्ण हो जाएंगी। बृहस्पति मंत्रों का जाप करने से भक्तों के मन में भय दूर होता है और आत्मविश्वास बढ़ता है। सभी उलझने दूर होती हैं और विचारों में स्पष्टता आती है। इन मंत्रों का जाप करने वाले व्यक्ति के घर और जीवन में शांति और समृद्धि आती है। विवाह में देरी नहीं होती और वर या वधू को अपने जीवन में सबसे अच्छा वर मिलता है। छात्र अच्छे अंक प्राप्त करके पढ़ाई में आगे बढ़ सकते हैं और आसानी से प्रतियोगी परीक्षाओं को पास कर सकते हैं। प्यारे भक्तों, बृहस्पति बीज मंत्र बीज ध्वनियों से बना है जो बृहस्पति ग्रह की शक्तियों का प्रतिनिधित्व करते हैं। इन बीज ध्वनियों का निर्धारित तरीके से नियमित जाप करने से बृहस्पति ग्रह को प्रसन्न करने के सभी लाभ मिल सकते हैं। घर में अगर आर्थिक स्थिति खराब है, कन्या का विवाह नहीं हो रहा, बेटा की नौकरी नहीं लग रही, यह मंत्र उसे समय काम आएगा। लेकिन मंत्र को सच्चे दिल से श्रद्धापूर्वक 108 बार ही करें। गुरुवार को बृहस्पति जी की पूजा होती है, जिनको देवताओं के गुरु की पदवी प्रदान की गई है। चार हाथों वाले बृहस्पति जी स्वर्ण मुकुट तथा गले में सुंदर माला धारण किए रहते हैं और पीले वस्त्र पहने हुए कमल आसन पर आसीन रहते हैं। इनके चार हाथों में स्वर्ण निर्मित दंड, रुद्राक्ष माला, पात्र और वरद मुद्रा शोभा पाती है। प्राचीन ऋग्वेद में बताया गया है कि बृहस्पति बहुत सुंदर है। ये सोने से बने महल में निवास करते हैं। इनका वाहन स्वर्ण निर्मित रथ है जो सूर्य के समान दीप्तिमान है एवं जिसमें सभी सुख सुविधाएं। महालक्ष्म्यष्टकण स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिं वाप्नोति राज्य प्राप्नोति सर्वदा। जो मनुष्य भक्तियुक्त होकर इस महालक्ष्म्यष्टक स्तोत्र का सदा पाठ करता है, वह सारी सिद्धियों और राजवैभव को प्राप्त कर सकता है। प्यारे भक्तों, वह कौन सा मंत्र है जिसके श्रवण मात्र से हमारे समस्त जीवन की जो भी कठिनाइयां बनी हुई है वह समाप्त हो जाएगी? यह जानने के लिए आप हमारी वीडियो में अंत तक रहें। लेकिन आप हमारे चैनल में नए हैं तो आप हमारे भक्ति सागर चैनल को सब्सक्राइब कर लीजिए। इससे सबसे पहले आपको हमारा नोटिफिकेशन आपके पास आए और आपकी दिनचर्या की शुरुआत मंत्रों के साथ हो। भगवान विष्णु और मां लक्ष्मी की कृपा पाने के लिए नियमित रूप से इनमें से किसी भी मंत्र का जाप जीवन के सभी संकट दूर करता है, धन वैभव की प्राप्ति होती है। लेकिन मंत्र जाप करते समय इस बात का ध्यान रखें कि मंत्रों का उच्चारण साफ और शुद्ध होना चाहिए, अन्यथा इसका फल नहीं मिलता। अगर आप किसी संपत्ति को प्राप्त करना चाहते हैं लेकिन आपकी कोशिश नाकाम हो रही है या किसी नौकरी में प्रमोशन चाहते हैं, कर्ज इत्यादि में घिरे हुए हैं, पुत्र की नौकरी नहीं लग रही है, कन्या का विवाह नहीं हो रहा, समस्त परेशानियां का निवारण इस मंत्र में है। इस मंत्र को प्रतिदिन अगर आपने 21 दिन लगातार कर लिया तो आपको अवश्य लाभ मिलेगा। आज के दिन अगर हम उनके मंत्रों का जाप श्रद्धा पूर्वक 108 बार करें तो हमारे मन चाही मनोकामनाएं पूर्ण होंगी। लेकिन मंत्र को सच्चे दिल से और श्रद्धा पूर्वक करें। अगर आपके पास वक्त नहीं है तो आप इस मंत्र को मोबाइल में चलाकर छोड़ दीजिए। श्रवण मात्र से प्रभु श्री राम की कृपा प्राप्त होगी और आपके सभी बिगड़े काम बनेंगे। तो चलिए भक्तों, मंत्र को शुरू करते हैं। तो चलिए प्यारे भक्तों, शुरू करते हैं वह मंत्र जिसके श्रवण मात्र से हमारे जीवन में से अंधकार हमेशा के लिए मिट जाएगा। लेकिन उससे पहले अगर आपको हमारी वीडियो पसंद आई है तो सच्चे दिल से एक लाइक, मेरे भक्ति सागर चैनल को सब्सक्राइब और कमेंट में राधे राधे। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं। योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं। वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं। वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगमिथ्यानज्ञं। वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथ। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं। वन्दे विष्णु भवहरं सर्वलोकैकनाथ। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथ। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथ। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथ। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथ। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेदिवर्णं सुभागं लक्ष्मीकान्तं कमलनयनं योगिमिथ्यानज्ञं वन्दे विष्णु भवहरं सर्वलोकैकनाथ।